ॐ ॐ ॐ ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरम् योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांशहस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Valmiki Ramayana session. We are in Balakanda. Now we are entering into the 61st Sarga tonight. Volunteers, please raise hands. Directly start. So those who want to volunteer, raise hands first only, so that depending upon the number of hands, I can distribute the verses. ललितमा एकषष्टितमः सर्गः। विश्वामित्रो महातेजाः विश्वामित्रो महातेजाः प्रस्थितान् वीक्ष्य तान् ऋषीन् प्रस्थितान् वीक्ष्य तान् ऋषीन् अब्रवीन्नरशार्दूल अब्रवीन्नरशार्दूल सर्वांस्तान् वनवासिनः। सर्वांस्तान् वनवासिनः। So there are 6 hands, 24 verses. Each will have 4. We'll do 4 together. महाविघ्नः प्रवृत्तोऽयम् महाविघ्नः प्रवृत्तोऽयम् दक्षिणामास्थितो दिशम् दक्षिणामास्थितो दिशम् दिशमन्यां प्रपत्स्यामः दिशमन्यां प्रपत्स्यामः तत्र तप्स्यामहे तपः तत्र तप्स्यामहे तपः पश्चिमायां विशालायां पश्चिमायां विशालायां पुष्करेषु महात्मनः पुष्करेषु महात्मनः सुखं तपश्चरिष्यामः सुखं तपश्चरिष्यामः सुखं तद्धि तपोवनम् सुखं तद्धि तपोवनम् एवमुक्त्वा महातेजाः एवमुक्त्वा महातेजाः पुष्करेषु महामुनिः पुष्करेषु महामुनिः तप उग्रं दुराधर्षम् तप उग्रं दुराधर्षम् तेपे मूलफलाशनः तेपे मूलफलाशनः विश्वामित्रो महातेजाः
प्रस्थितान् वीक्ष्य तान् ऋषीन् अब्रवीन्नरशार्दूल सर्वांस्तान् वनवासिनः महाविघ्नः प्रवृत्तोऽयम् दक्षिणामास्थितो दिशमन्यां प्रपत्स्यामः तत्र तप्स्यामहे तपः पश्चिमायां विशालायां पुष्करेषु महात्मनः सुखं तपश्चरिष्यामः सुखं दधितपोवनम् एवमुक्त्वा महातेजाः पुष्करेषु महामुनिः तप उग्रं दुराधर्षम् तेपे मूलफलाशनः I'll call you again for the next chapter. Perceiving the aforesaid rishis who dwelt in woods about to depart, the highly glorious Vishwamitra, O Rama, a tiger among men, now spoke to them all in the following words. This great impediment in the shape of Trishanku has come over the southern quarter. Hence, we shall seek another quarter and practice asceticism there. We shall smoothly practice asceticism in the woods by the side of Pushkara lakes in the extensive western region. O high-souled ones, for delightful is that forest meant for austerities. Having spoken thus, the great sage Vishwamitra, who was highly glorious, began to practice severe asceticism, which was difficult to put down, living on roots and fruits alone. Vishwamitro Mahatejaha Prasthitan Vikshatan Rishit Abraveenarashardula Sarvamstan Vanavasinaha Mahavigna Pravrittoyam Dakshinamastito Disham Dishamanyam Prapatsyamaha Tatra Tapsyamahe Tapaha Paschimayam Vishalayam Pushkareshu Mahatmanaha Sukham Tapascharishyamaha Sukham Tadhitapovanam Evamukva Mahatejaha Pushkareshu Mahamunihi Tapaugrandurādharsham Pepe Mulaphalashanaha. Padmaji, next 4. Don't lower your hands. Next chapter we need again. एतस्मिन्नेव काले तु अयोध्याधिपतिर्महान् अम्बरीष इति ख्यातः अम्बरीष इति ख्यातः यष्टुं समुपचक्रमे तस्य वै यजमानस्य पशुमिन्द्रो जहारः प्रणष्टे तु पशौ विप्रः राजानमिदमब्रवीत् पशुरभ्याहृतो राजन् प्रणष्टस्तव दुर्नयात् अरक्षितारं राजानम् घ्नन्ति दोषा नरेश्वर प्रायश्चित्तं महध्येतत् then starting naram va purusharshava आनयस्व पशुं शीघ्रम् यावत् कर्म प्रवर्तते एतस्मिन्नेव काले तु अयोध्याधिपतिर्महान् अम्बरीष इति ख्यातः यष्टुं समुपचक्रमे
तस्य वै यजमानस्य पशुमिन्द्रो जहारः प्रनष्टे तु पशौ विप्रः राजानमिदमब्रवीत् पशुरभ्यो हृतो राजन् प्रनष्टस्तव दुर्नयात् अरक्षितारं राजानं घ्नन्ति दोषा नरेश्वर प्रायश्चित्तं महद्येतत् नरं वा पुरुषर्षभ आनयस्व पशून् शीघ्रं यावत् कर्म प्रवर्तते Karma pravartate. Hitva. Good. Well done. At this very time, the great king of Ayodhya, known by the name of Ambarisha, for his part began to perform a horse sacrifice. Even while he was carrying on his sacrificial performance, Indra stole away the sacrificial animal, so it is said. The animal having mysteriously disappeared, the archpriest officiating at the sacrifice addressed the following words to the king. The sacrificial animal brought here, O king, has disappeared through your negligence. Sins accruing from such negligence destroy the king who fails to guard his sacrifice, O ruler of men. Hunt out and quickly bring back, O jewel among men, the lost animal or the human beast as a substitute before the sacrifice actually commences. For such is the principal atonement prescribed by the scriptures for the sin incurred by you through the loss of the consecrated animal. एतस्मिन्नेव काले तु अयोध्याधिपतिर्महान् अम्बरीष इति ख्यातः यष्टुं समुपचक्रमे तस्य वै यजमानस्य पशुमिन्द्रो जहारः प्रणष्टे तु पशौ विप्रः राजानमिदमब्रवीत् पशुरभ्याहृतो राजन् प्रणष्टस्तव दुर्नयात् अरक्षितारं राजानं घ्नन्ति दोषा नरेश्वर प्रायश्चित्तं महध्येतत् नरं वा पुरुषर्षभ आनयस्व पशून् शीघ्रं यावत् कर्म प्रवर्तते. लताजी, नेक्स्ट 4. उपाध्याय वच श्रुत्वा उपाध्याय वच श्रुत्वा स राजा पुरुषर्षभः अन्वियेष महाबुद्धिः पशुङ्गोभिः सहस्रशः देशान् जनपदांस्तान् नगराणि वनानि च आश्रमाणि च पुण्यानि मार्गमाणो महीपतिः सपुत्रसहितं तात सभार्यं रघुनन्दन भृगुतुङ्गे समासीनं रुचिकं सन्ददर्शः तमुवाच महातेजाः प्रणम्याभिप्रसाद्य च महर्षिं तपसा दीप्तं राजर्षिरमितप्रभः उपाध्याय वच श्रुत्वा स राजा पुरुषर्षभः अन्वियेष महाबुद्धिः पशुङ्गोभिः सहस्रशः देशान् जनपदांस्तान् नगराणि वनानि च आश्रमाणि च पुण्यानि मार्गमाणो महीपतिः सपुत्रसहितं तात सभार्यं रघुनन्दन भृगुतुङ्गे समासीनं
ऋचीकं सन्ददर्शः तमुवाच महातेजाः प्रणम्याभिप्रसाद्य च महर्षिं तपसा दीप्तं राजर्षिरमितप्रभः. Okay, let us see. Hearing the injunction of the family priest and taking with him thousands of cows for being given in exchange or demand, that highly intelligent king, a veritable jewel among men, searched for a human beast to be sacrificed in place of the sacrificial horse. Carrying on his search for the stolen horse as well as for a human substitute through different principalities and their subdivisions, cities, woodlands, and holy hermitages, the aforesaid king, O dear Rama, scion of Prabhu, saw at those quarters on Mount Bhrugutunga, mountain peak associated with sage Bhrugu, one of the 9 mind-born sons of Brahma, Manasputra. The sage Richika sitting at ease with his sons and wife, so the tradition goes. Upadhyaya vacha shrutva saraja purusharbha अन्वियेष महाबुद्धिः पशुङ्गोभिः सहस्रशः देशान् जनपदां संस्थान् नगराणि वनानि च आश्रमाणि च पुण्यानि मार्गमाणो महीपतिः सपुत्रसहितं तात सभार्यं रघुनन्दन भृगुतुङ्गे समासीनं ऋचीकं सन्ददर्शः. सजीव जी. पृष्ट्वा सर्वत्र कुशलम्. Varshaji, one more verse you need to chant. Tamuvacha. Then I'll read the meaning, then I'll get it. पृष्ट्वा सर्वत्र कुशलम् रुचिकन्तमिदं वचः ऋचीकन्तमिदं वचः गवांशतसहस्रेण विक्रीणीषे सुतं यदि पशोरर्थे महाभाग कृतकृत्योऽस्मि भार्गव सर्वे परिगता देशाः यज्ञियन्न लभे पशुम् दातुमर्हसि मूल्येन सुतमेकमितो मम एवमुक्तो महातेजाः ऋचीकस्त्वब्रवीद्वचः नाहं ज्येष्ठं नरश्रेष्ठ विक्रीणीयां कथञ्चन ऋचीकस्य वच श्रुत्वा तेषां माता महात्मनां पृष्ट्वा सर्वत्र कुशलं ऋचीकन्तमिदं वचः गवांशतसहस्रेण विक्रीणीषे सुतं यदि पशोरर्थे महाभाग कृतकृत्योऽस्मि भार्गव सर्वे परिगता देशाः यज्ञियन्न लभे पशुम् दातुमर्हसि मूल्येन सुतमेकमितो मम एवमुक्तो महातेजाः ऋचिकस्त्वब्रवीद्वचः नाहं ज्येष्ठं नरश्रेष्ठ विक्रीणीयां कथञ्चन ऋचिकस्य वच श्रुत्वा तेषां माता महात्मनाम्. Bowing low to him and thereby securing his goodwill,
and also inquiring after his all-round welfare, the highly glorious Ambarisha, a royal sage who was possessed of infinite splendor, addressed the following submission to that sage Ruchika, aglow with spiritual energy acquired through ascesis. If for a lack of cows you agree to sell one of your sons in my favor for being used as a sacrificial animal, O highly blessed one, I shall feel accomplished of purpose. O sign of Prabhu, all territories have been ransacked by me, but I have not yet recovered the sacrificial horse. तमुवाच महातेजाः प्रणम्याभिप्रसाद्य च महर्षिं तपसा दीप्तं राजर्षिरमितप्रभः पृष्ट्वा सर्वत्र कुशलं ऋचीकन्तमिदं वचः गवां शतसहस्रेण विक्रीणीषे सुतं यदि पशोरर्थे महाभाग कृतकृत्योऽस्मि भार्गव सर्वे परिगता देशाः Yatniyannalabhe pashum. Oh, the next verse also. Be pleased, therefore, to deliver one of these sons to me for consideration. Requested thus by the king, the highly glorious sage Richika, for his part, spoke as follows. Datumarhasi mulyena sutamekam mama eva mukto mahatejaha Richikastvabravit vachaha. Next verse with next meaning I'll take up. Radha Krishnan ji, next 4 verses. उवाच नरशार्दूलम् उवाच नरशार्दूलम् अम्बरीशमिदं वचः अम्बरीषमिदं वचः अविक्रेयं सुतं ज्येष्ठम् अविक्रेयं सुतं ज्येष्ठम् भगवानाह भार्गवः भगवानाह भार्गवः ममापि दैतं विद्धे ममापि दैदं विद्धि कनिष्ठं शुनकं प्रभो कनिष्ठं शुनकं प्रभो तस्मात् कनीयसं पुत्रम् तस्मात् कनीयसं पुत्रम् न दास्ये तव पार्थिव न दास्ये तव पार्थिव प्रायेण हि नरश्रेष्ठ प्रायेण हि नरश्रेष्ठ ज्येष्ठाः पितृषु वल्लभाः ज्येष्ठाः पितृषु वल्लभाः मातॄणां च कनीयांसः मातॄणां च कनीयांसः तस्माद्रक्ष्ये कनीयसम् तस्माद् रक्ष्ये कनीयसम् उक्तवाक्ये मुनौ तस्मिन् उक्तवाक्ये मुनौ तस्मिन् मुनिपत्न्यां तथैव च मुनिपत्न्यां तथैव च शुनश्चेप स्वयं राम शुनश्चेव स्वयं राम मध्यमो वाक्यमब्रवीत् मध्यमो वाक्यमब्रवीत् उवाच नरशार्दूलम् अम्बरीषमिदं वचः अविक्रेयं सुतं ज्येष्ठं भगवानाह भार्गवः ममापि दैदं विद्धि कनिष्ठं शुनकं प्रभो कनिष्ठं or कनिष्ठं कनिष्ठं We have a look, कनिष्ठं just give ममापि दैतं कनिष्ठम् कनिष्ठं ममापि दैदं विद्धि कनिष्ठं शुनकं प्रभो तस्मात् कनीयसं पुत्रं न दास्ये तव पार्थिव प्रायेण हि नरश्रेष्ठ ज्येष्ठाः पितृषु वल्लभाः मातॄणां च कनीयांसः तस्माद् रक्ष्ये कनीयसम् उक्तवाक्ये मुनौ तस्मिन् मुनिपत्न्यां तथैव च शुनश्चेव स्वयं राम मध्यमो वाक्यमब्रवीत् Thank you, Radha Krishnan ji.
I'm not prepared to sell my eldest boy on any account, O jewel among men. Hearing the answer of Ruchika, her husband, the mother of those high-minded boys, addressed the following words to Ambarisha, a tiger among men. The venerable Ruchika, scion of sage Bhrigu, declares our eldest son as too precious to be sold. No, Shunaka too, the youngest, to be my favorite, O Lord. Therefore, I shall not hand over my youngest son to you, O ruler of the earth. For, as a general rule, O jewel among men, eldest sons are the pets of their fathers, while the youngest are the darlings of their mothers. Hence, I shall retain the youngest. The sage, having replied as above, and his wife too having spoken, even as she had done, O Rama, Shurakshepa, the middle one, uttered the following words of his own accord. नाहं ज्येष्ठं नरश्रेष्ठ नाहं ज्येष्ठं नरश्रेष्ठ विक्रीणीयां कथञ्चन ऋचिकस्य वचः श्रुत्वा तेषां माता महात्मना उवाच नरशार्दूलम् अम्बरीषमिदं वचः अविक्रेयं सुतं ज्येष्ठं भगवानाह भार्गवः ममापि दयितं विद्धि कनिष्ठं शुनकं प्रभो तस्मात् कनीयसं पुत्रं न दास्ये तव पार्थिव प्रायेण हि नरश्रेष्ठ ज्येष्ठाः पितृषु वल्लभाः मातॄणां च कनीयांसः तस्माद् रक्ष्ये कनीयसम् उक्तवाक्ये मुनौ तस्मिन् मुनिपत्न्यां तथैव च शुनश्शेप स्वयं राम मध्यमो वाक्यमब्रवीत्. Nikhilaji, complete the chapter as well. Pita jeshthamavikreyam. You can unmute yourself. Unmute. Muted. Okay. पिता ज्येष्ठमविक्रेयम् माता चाह कनीयसम् माता चाह कनीयसम् विक्रेयं मध्यमं मन्ये विक्रेयं मध्यमं मन्ये राजपुत्र नयस्व माम् राजपुत्र नयस्व माम् अथ राजा महाबाहो अथ राजा महाबाहो वाक्यान्ते ब्रह्मवादिनः वाक्यान्ते ब्रह्मवादिनः हिरण्यस्य सुवर्णस्य हिरण्यस्य सुवर्णस्य कोटिभिरत्नराशिभिः कोटिभिरत्नराशिभिः गवां शतसहस्रेण गवांशतसहस्रेण शुनश्शेपन्नरेश्वरः शुनश्शेपन्नरेश्वरः गृहीत्वा परमप्रीतः गृहीत्वा परमप्रीतः जगामरघुनन्दन जगामरघुनन्दन अम्बरीषस्तु राजर्षि अम्बरीषस्तु राजर्षिः नो विसर्ग नो विसर्ग उषाजी No? Oh, sorry. I heard it as sorry. Ambarishastu Rajarshi. Visarga will be there or what? Ambarishaha Rajarshihi. Visarga will be there. Because Rajarshi will be for Ambarishaha. Ambarishastu Rajarshihi. Thank you. Ambarishastu Rajarshihi. रथमारोप्य सत्वरः रथमारोप्य सत्वरः शुनश्शेपं महातेजाः शुनश्शेपं महातेजाः जगामाशु महायशाः जगामाशु महायशाः ॐ तत्सत्
ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे इत्यार्षे श्रीमद् रामायणे वाल्मीकिहे आदिकाव्ये वाल्मीकीये आदिकाव्ये बालकाण्डे एकषष्टितमः सर्गः। हरि ओम् तत्सत्। बालकाण्डे एकषष्टितमः सर्गः हरि ओम् तत्सत् पिता ज्येष्ठमविक्रेयं माता चाहकनीयसं विक्रेयं मध्यमं मन्ये राजपुत्रनयस्व माम् अथ राजा महाबाहो वाक्यान्ते ब्रह्मवादिनः हिरण्यस्य सुवर्णस्य कोटिभिरत्नराशिभिः गवांशतसहस्रेण शुनश्चेपन्नरेश्वरः गृहीत्वा परमप्रीतः जगाम रघुनन्दन अम्बरीषस्तु राजर्षिः रथमारोप्य सत्वरः शुनश्चेपं महातेजाः जगामाशु महायशाः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकषष्टितमः सर्गः हरि ओम् तत्सत् Father pronounces the eldest to be unsaleable, and mother speaks of the youngest as such. I thereby conclude the middle one, that is myself, to be worthy of being disposed of. Take me away, therefore, King, a king's son yourself, taking Shunashepa at once with him in exchange for tens of millions of silver and gold coins, heaps of precious stones, and lakhs of cows at the end of the aforesaid utterance of the Brahmana boy, who was an expositor of the Vedas, O mighty armed Rama, the scion of Raghu, King Ambarisha, a ruler of men, departed highly pleased. Quickly placing Shunashepa in his chariot, the exceedingly glorious and highly illustrious Ambarisha, a royal sage, hurriedly left for his capital. Thus ends the canto 61 of Balakanda of the glorious Ramayana of Valmiki, the work of a Rishi and the oldest epic. पिता ज्येष्ठमविक्रेयं माता चाहकनीयसं विक्रेयं मध्यमं मन्ये राजपुत्रनयस्व माम् अथ राजा महाबाहो वाक्यान्ते ब्रह्मवादिनः हिरण्यस्य सुवर्णस्य कोटिभिरत्नराशिभिः गवांशतसहस्रेण शुनश्चेपन्नरेश्वरः गृहीत्वा परमप्रीतः जगाम रघुनन्दन अम्बरीषस्तु राजर्षिः रथमारोप्य सत्वरः शुनश्चेपं महातेजाः जगामाशु महायशाः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकषष्टितमः सर्गः हरि ओम् तत्सत् श्री सीतारामचन्द्रार्पणमस्तु. Let's enter immediately the next chapter with His grace. Yes, Laritama. Shunashepanarashreshtha सुनश्चेपन्नरश्रेष्ठ गृहीत्वा तु महायशाः गृहीत्वा तु महायशाः व्यश्रमत् पुष्करे पुष्करे राजा निखिला जी व्यश्रमत् पुष्करे राजा wait ma व्यश्रमत् पुष्करे राजा व्यश्रमत् पुष्करे राजा मध्याह्ने रघुनन्दन मध्याह्ने रघुनन्दन तस्य विश्रममाणस्य Am I audible now? Okay. It's okay, Nikhila ji, it happens, it's fine.
तस्य विश्रममाणस्य तस्य विश्रममाणस्य शुनश्शेपो महायशाः शुनशेपो महायशाः पुष्करं ज्येष्ठमागम्य पुष्करं ज्येष्ठमागम्य विश्वामित्रं ददर्शः विश्वामित्रं तदर्शः तप्यन्तं ऋषिभिः सार्धम् तप्यन्तं ऋषिभिः सार्धम् मातुलं परमातुरः मातुलं परमातुरः षण्णवदनो दीनः विषण्णवदनो दीनः तृष्णया च श्रमेण च तृष्णया च श्रमेण च पपाताङ्के मुने राम पपाताङ्के मुने राम वाक्यं चेदमुवाचः वाक्यं चेदमुवाचः न मेऽस्ति माता न पिता न मेऽस्ति माता न पिता ज्ञातयो बान्धवः कुतः ज्ञातयो बान्धवाः कुतः तुमर्हसि मां सौम्य त्रातुमर्हसि मां सौम्य कर्मेण मुनिपुङ्गव धर्मेण मुनिपुङ्गव मुनि मुनि धर्मेण मुनिपुङ्गव माता त्वं हि नरश्रेष्ठ त्राता त्वं हि नरश्रेष्ठ सर्वेषां त्वं हि भावनः सर्वेषां त्वां हि भावनः शुनशेपन्नरश्रेष्ठ गृहीत्वा तु महायशाः व्यस्रवत्पुष्करे राजा मध्याह्ने रघुनन्दन तस्य विश्रममानस्य शुनशोपो महायशाः पुष्करं ज्येष्ठमागम्य विश्वामित्रं ददर्शः तप्यन्तं ऋषिभिः सार्धम् मातुलं परमातुरः विषण्णवदनो दीनः तृष्णया च श्रमेण च पपाताङ्के मुने राम वाक्यं चेदमुवाचः न मेऽस्ति माता न पिता ज्ञातयो बान्धवाः कुतः त्रातुमर्हसि मां सौम्य धर्मेण मुनिपुङ्गव त्राता त्वं हि नरश्रेष्ठ सर्वेषां त्वं हि भावनः Thank you, Nath. Taking Shunashepa with him, O jewel among men, the highly illustrious King Ambarisha for his part rested at Pushkara at noon, O scion of Raghu. Making his way to the elder named Pushkara, there being two other lakes in the vicinity of the main lake, known as the middle and the younger Pushkara respectively, while the latter was taking rest, the highly renowned Shunashepa, so the tradition goes, saw his maternal uncle. The asterisk marks is there. Let's read what it is. It has already been mentioned in verse 7 of this canto 34 that Vishwamitra had a sister Satyavati by name, who was given in marriage to Ruchika. It was of this Satyavati and Shunashepa was presumably born. Okay. Vishwamitra practicing austerities with other sages. Nay, pulling a long face and looking miserable from thirst or desire to live and fatigue, the boy who was sore afflicted sank into sage's lap, O Rama, and spoke as follows. So it is said, there is no mother or father to me. How then could there be any kinsmen or relations? Be pleased to deliver me, O gentle sir, in the name of piety, O jewel among the sages, for you are the redeemer of all as well as their benefactor. Shunashepanara Shrestha
गृहीत्वा तु महायशाः व्यश्रमत्पुष्करे राजा मध्याह्ने रघुनन्दन इति। तस्य विश्रममाणस्य शुनश्शेफो महायशाः पुष्करं ज्येष्ठमागम्य विश्वामित्रं ददर्शः तप्यन्तं ऋषिभिः सार्धं मातुलं परमातुरः विषण्णवदनो दीनः तृष्णया च श्रमेण च पपाताङ्के मुने राम वाक्यं चेदमुवाचः न मेऽस्ति माता न पिता ज्ञातयो बान्धवः कुतः त्रातुमर्हसि मां सौम्य धर्मेण मुनिपुङ्गव भ्राता त्वं हि नरश्रेष्ठ सर्वेषां त्वं हि भावनः। Padmaji, next 4 verses. राजा च कृतकार्यः स्यात् राजा च कृतकार्यः स्यात् अहं दीर्घायुरव्ययः अहं दीर्घायुरव्ययः स्वर्गलोकमुपाश्नीयाम् स्वर्गलोकमुपाश्नीयाम् तपस्तप्त्वा ह्यनुत्तमम् तपस्तप्त्वा ह्यनुत्तमम् समेनाथो ह्यनाथस्य समेनाथो ह्यनाथस्य भवभव्येन चेतसा भवभव्येन चेतसा देव पुत्रं धर्मात्मन् न एण्डिङ्ग् पितेव पुत्रं धर्मात्मन् त्रातुमर्हसि किल्बिषात् त्रातुमर्हसि किल्बिषात् तस्य तद्वचनं श्रुत्वा तस्य तद्वचनं श्रुत्वा विश्वामित्रो महातपाः विश्वामित्रो महातपाः सान्त्वयित्वा बहुविधम् सान्त्वयित्वा बहुविधम् पुत्रानिदमुवाचः पुत्रानिदमुवाचः यत्कृते पितरः पुत्रा यत्कृते पितरः पुत्राः जनयन्ति शुभार्थिनः जनयन्ति शुभार्थिनः परलोकहितार्थाय परलोकहितार्थाय तस्य कालोऽयमागतः तस्य कालोऽयमागतः राजा च कृतकार्यः स्यात् अहं दीर्घायुरव्ययः स्वर्गलोकमुपाश्नीयाम् तपस्तप्त्वा ह्यनुत्तमम् समेनाथो ह्यनाथस्य भवभव्येन चेतसा पितेव पुत्रं धर्मात्मन् त्रातुमर्हसि किल्बिषात् तस्य तद्वचनं श्रुत्वा विश्वामित्रो महातपाः सान्त्वयित्वा बहुविधम् पुत्रानिदमुवाचः यत्कृते पितरः पुत्राः जनयन्ति शुभार्थिनः परलोकहितार्थाय तस्य कालोऽयमागतः। Thank you, Padmaji. Pray. So arrange that the king Ambarisha may realize his object in the shape of a reward of his projected sacrifice, while I may be saved from death and attaining a long life and practicing austerities. Ascend to the celestial plane, the highest of all the 3 worlds. So he wants to be part of sacrifice also and not get killed also. Means please the king also, not get death also. With a cheerful mind, indeed, be you celebrated as you are, a protector to me, a forlorn child. You ought to protect me, O pious soul, against adversity born of sin, even as a father protects his son. Hearing the aforesaid prayer of Shunashepa and consoling in many ways,
The great ascetic Vishwamitra spoke to his own sons as follows. So it is said, the time has just come for ensuring our good in the other world, for which father's desirous of blessings begets son. Raja chakritakarya syat aham dirghayuravyayah swargalokam tapastatvahyanuttamam name natho yanathasya bhavavyena chetasa piteva putran dharmatman ratumarhasi kilbishat tasya tadvachanam shrutva vishwamitro mahatapah सांत्वयित्वा बहुविधम् पुत्रानिदमुवाचः यत्कृते पितरः पुत्रान् जनयन्ति शुभार्थिनः परलोकहितार्थाय तस्य कालोऽयमागतः. Lataji, do 5 verses. Okay. अयं मुनिसुतो बालः अयं मुनिसुतो बालः मत्तः शरणमिच्छति मत्तः शरणमिच्छति अस्य जीवितमात्रेण अस्य जीवितमात्रेण प्रियं कुरुत पुत्रकाः प्रियं कुरुत पुत्रकाः सर्वे सुकृतकर्माणः सर्वे सुकृतकर्माणः सर्वे धर्मपरायणाः सर्वे धर्मपरायणाः भूता नरेन्द्रस्य पशुभूता नरेन्द्रस्य तृप्तिमग्नेः प्रयच्छत तृप्तिमग्रेः प्रयच्छत अग्रे अग्नि अग्ने ओ तृप्तिमग्नेः प्रयच्छतः न प्रयच्छतः सारी नो विसर्ग प्रयच्छत नाथ वांशशुनशेपः नाथ वांश्च शुनशेपः यज्ञश्चाविघ्नतो भवेत् यज्ञश्च विघ्नतो भवेत् देवतास्तर्पिताश्च स्युः देवतास्तर्पिताश्च स्युः मम चापि कृतं वचः मम चापि कृतं वचः मुनेस्तद्वचनं श्रुत्वा मुनेस्तद्वचनं श्रुत्वा तदुच्छन्दादयः सुताः मधुच्छन्दादयः सुताः साभिमानन् नरश्रेष्ठ साभिमानन् नरश्रेष्ठ सलीलमिदमब्रुवन् सलीलमिदमब्रुवन् कथमात्मसुतान् हित्वा कथमात्मसुतान् हित्वा त्रायसेन्यसुतं विभो त्रायसेन्यसुतं विभो कार्यमिव पश्यामः अकार्यमिव पश्यामः त्वमांसमिव भोजने श्वमांसमिव भोजने अयं मुनिसुतो बालः मत्तः शरणमिच्छति अस्य जीवितमात्रेण प्रियं कुरुत पुत्रकाः सर्वे सुकृतकर्माणः सर्वे धर्मपरायणाः पशुभूता नरेन्द्रस्य तृप्तिमग्नेः प्रयच्छत नाथ वांश्च शुनशेपः यज्ञश्च विघ्नतो भवेत् देवतास्तर्पिताश्च स्युः मम देवतास्तर्पिताश्च स्युः देवतास्तर्पिताश्च स्युः मम चापि कृतं वचः मुनेस्तद्वचनं श्रुत्वा मधुच्छन्दादयः सुताः साभिमानन् नरश्रेष्ठ सलीलमिदमब्रुवन् कथमात्मसुतान् correct go continue
कथमात्मसुतान् हित्वा त्रायसेन्यसुतं विभो अकार्यमिव पश्यामः श्वमांसमिव भोजने. Okay. Thank you, Lataji. While Nikhilaji's hand is down, divided the verses accordingly. Let us see now what happens. This son of a hermit, who is yet a child, seeks deliverance through me. Do him a good turn, my dear sons, by merely parting with your own life. You are all engaged in virtuous acts and are all devoted to duty, taking the place of a victim at the sacrificial performance of the king Ambarisha, afford satisfaction to the god of fire. In this way, not only will Shunakshepa find a protector in us and secure deliverance from death, but the sacrifice of Ambarisha will also be completed without any let or hindrance. Nay, the gods will have been propitiated and my pledge of security given to him redeemed. Hearing the aforesaid exhortation of Vishwamitra, O jewel among men, the sons, of whom Madhuchandas was the oldest, proudly and lightly replied as follows. How is it that you proceed to save another's son, parting with your own sons, O mighty sage? We reckon this attempt of yours to be almost as sacrilegious as mixing the flesh of a dog in one's dish. अयं मुनिसुतो बालः मत्तः शरणमिच्छति अस्य जीवितमात्रेण प्रियं कुरुत पुत्रकाः सर्वे सुकृतकर्माणः सर्वे धर्मपरायणाः पशुभूता नरेन्द्रस्य तृप्तिमग्नेः प्रयच्छत नाथवांश्च शुनश्शेपः यज्ञश्चाविघ्नतो भवेत् देवतास्तर्पिताश्च स्युः मम चापि कृतं वचः मुनेस्तद्वचनं श्रुत्वा मधुच्छन्दादयः सुताः साभिमानन् नरश्रेष्ठ सलीलमिदमब्रुवन् प्रथमात्मसुतान् हित्वा त्रायसेन्यसुतं विभो अकार्यमिव पश्यामः श्वमांसमिव भोजने. सचिव जी. Next 5. तेषां तद्वचनं श्रुत्वा तेषां तद्वचनं श्रुत्वा तेषां तत् नकारा न तेषां तद्वचनं श्रुत्वा पुत्राणां मुनिपुङ्गवः पुत्राणां मुनिपुङ्गवः क्रोधसंरक्तनयनः क्रोधसंरक्तनयनः व्याहर्तुमुपचक्रमे निस्साध्वसमिदं प्रोक्तम् धर्मादपि विगर्हितम् अतिक्रम्य तु मद्वाक्यम् दारुणं रोमहर्षणम् स्वमांसभोजिनः सर्वे वासिष्ठा इव जातिषु पूर्णं वर्षसहस्रन्तु पृथिव्यामनुवत्स्यथ वत्स्यथ कृत्वा शापसमायुक्तान् पुत्रान् मुनिवरस्तदा शुनश्शेपमुवाचार्तन् कृत्वा रक्षान् निरामयाम् पवित्रपाशैराबद्धः
रक्तमाल्यानुलेपनः वैष्णवयूपमासाद्य वैष्णवयूपमासाद्य वाग्भिरग्निमुदाहरण वाग्भिरग्निमुदारः उदाहर उदाहर not उदारः वाग्भिरग्निमुदाहर वाग्भिरग्निमुदाहर इमे च गाथे द्वे दिव्ये इमे च गाथे द्वे दिव्ये गायेथा मुनिपुत्रक गायेथा मुनिपुत्रक अम्बरीषस्य यज्ञेऽस्मिन् अम्बरीषस्य यज्ञेऽस्मिन् ततः सिद्धिमवाप्स्यसि ततः सिद्धिमवाप्स्यसि तेषां तद्वचनं श्रुत्वा पुत्राणां मुनिपुङ्गवः क्रोधसंरक्तनयनः व्याहर्तुमुपचक्रमे निसाध्वसमिदं प्रोक्तं धर्मादपि विगर्हितम् अतिक्रम्य तु मद्वाक्यं दारुणं रोमहर्षणम् श्वमांसभोजिनः सर्वे वासिष्ठा इव जातिषु पूर्णं वर्षसहस्रं तु पृथिव्यामनुवस्यथ कृत्वा शापसमायुक्तान् पुत्रान् मुनिवरस्तदा शुनशेपमुवार्चार्थं कृत्वा रक्षान् निरामयां पवित्रपाशैराबद्धः रक्तमाल्यानुलेपनः वैष्णवयुपमासाद्य वाग्भिरग्निमुदाहर इमे च गाथे द्वे दिव्ये गायेथा मुनिपुत्रक अम्बरीषस्य यज्ञेऽस्मिन् ततः सिद्धिमवाप्स्यसि Hearing the aforesaid comment of his above named sons, Vishwamitra, jewel among sages, proceeded to curse them as follows, his eyes bloodshot through anger. This reply, given by you disregarding my exhortation, is intrepid, nay, divorced from piety, sharp and shocking too. Like the sons of Vasishtha, therefore, you shall be born on earth among the low-born classes, such as the Chandalas and Mushtikas, and living on the flesh of dogs, drag your wretched existence for full 1,000 years. Having thus subjected his sons to a curse as aforesaid, Vishwamitra, the foremost of hermits, then spoke to the wretched Shunashepa as follows, ensuring protection free from disease to him by means of mystic spells. Scrambling to the sacrificial post sacred to Lord Vishnu, when you have been bound with cords of darpa grass and adorned with wreath of crimson flowers and bedaubed with red sandal paste for being offered as a victim at the sacrificial performance of King Ambarisha, glorify through the sacred fire Indra and Lord Vishnu by means of glories addressed to them, and then you would do well to chant the two excellent psalms, including invoking the two aforementioned deities, which I am presently going to teach you, O dear son of sage Richika. Thereby you will attain your object in the shape of deliverance from death at the projected sacrificial performance of King Ambarisha. So to invoke Vishnu and Indra by some mantra at the time of sacrifice. Sacrifice will also complete and he will also not die. तेषां तद्वचनं श्रुत्वा पुत्राणां मुनिपुङ्गवः क्रोधसंरक्तनयनः व्याहर्तुमुपचक्रमे निस्साध्वसमिदं प्रोक्तं धर्मादपि विगर्हितम् अतिक्रम्य तु मद्वाक्यं दारुणं रोमहर्षणं श्वमांसभोजिनः सर्वे वासिष्ठा इव जातिषु पूर्णं वर्षसहस्रं तु पृथिव्यामनुवत्स्यथ कृत्वा शापसमायुक्तान् पुत्रान् मुनिवरस्तदा शुनश्शेपमुवाचार्तं कृत्वा रक्षान् निरामया पवित्रपाशैराबद्धः रक्तमाल्यानुलेपनः
वैष्णवयूपमासाद्य वाग्भिरग्निमुदाहर इमे च गाथे द्वे दिव्ये गायेथा मुनिपुत्रकः गायेथा मुनिपुत्रक अम्बरीषस्य यज्ञेऽस्मिन् ततः सिद्धिमवाप्स्यसि. Radha-Krishna-ji for next 4 verses. शुनश्शेपो गृहीत्वा ते शुनश्शेवो गृहीत्वा ते द्वे गाथे सुसमाहितः द्वे गाथे सुसमाहितः त्वरया राजसिंहन्तम् त्वरया राजसिंहन्तम् अम्बरीषमुवाचः. अम्बरीषमुवाचः. Somebody put in Daily Gita asking for 10 minutes because we won't finish. We have 8 verses to go. Rajasimha Mahabuddhe राजसिंह महाबुद्धे शीघ्रं गच्छावहे वयम् शीघ्रं गच्छावहे वयम् निवर्तयस्व राजेन्द्र निवर्तयस्व राजेन्द्र दीक्षां च समुदाहर दीक्षां च समुदाहर तद्वाक्यं ऋषिपुत्रस्य तद्वाक्यं ऋषिपुत्रस्य श्रुत्वा हर्षसमन्वितः श्रुत्वा हर्षसमन्वितः जगाम नृपतिः शीघ्रम् जगाम नृपतिः शीघ्रम् यज्ञवाटमतन्द्रितः यज्ञवाडमदन्त्रितः तदस्यानुमते राजा सदस्यानुमते राजा प्रकृतलक्षणम् पवित्रकृतलक्षणम् पशु रक्ताम्बरं कृत्वा पशुं रक्ताम्बरं कृत्वा यूपेतं समबन्धयत् यूपेतं समबन्धयत् शुनश्शेबो गृहीत्वा ते द्वे गाथो सुसमाहितः त्वरया राजसिंहं तम् अम्बरीषमुवाचः राजसिंह महाबुद्धे शीघ्रं गच्छावहे वयम् निवर्तयस्व राजेन्द्र दीक्षां च समुदाहर तद्वाक्यं ऋषिपुत्रस्य श्रुत्वा हर्षसमन्वितः जगाम नृपतिः शीघ्रं यज्ञवाडमदन्त्रितः सदस्यानुमते राजा पवित्रकृतलक्षणम् पशुं रक्ताम्बरं कृत्वा यूपेतं समबन्धयत्. Thank you, Radha-Krishna-ji. Learning the aforementioned couple of psalms as taught by Vishwamitra with a fully concentrated mind, Shunakshepa hastily spoke to the king Ambarisha, a lion among the kings, as follows. O highly intelligent monarch, O lion among kings, let us both quickly proceed to our destination. Go through the ceremony of consecration of the sacrifice, O king of kings, and conclude the sacrifice without any hitch or rub. Filled with joy to hear the aforesaid request of the sage's son, Shunashepa, the king Ambarisha quickly reached the sacrificial enclosure, shaking off all lethargy. Having bound Shunashepa, the sacrificial victim, with a cord of darbha grass, and thereby providing him with the distinctive mark of a victim, and dressing him in red attire, the king, who acted upon the advice of the superintending priest, firmly tied him to the sacrificial post. Shunashepo gृहीत्वा ते द्वे गाथे सुसमाहितः वरया राजसिंहन्तम् अम्बरीषमुवाचः राजसिंहमहायुबुद्धे शीघ्रं गच्छावहे वयम् निवर्तयस्व राजेन्द्र दीक्षां च समुदाहर
तद्वाक्यं ऋषिपुत्रस्य श्रुत्वा हर्षसमन्वितः जगाम नृपतिः शीघ्रं यज्ञवाटमतन्द्रितः सदस्यानुमते राजा पवित्रकृतलक्षणं पशुं रक्ताम्बरं कृत्वा यूपेतं समबन्धयत्. I thought first you went, so Sanjeev ji got some extra verses. Then I saw you back, then I changed again back the Thank you, verses. Vashaji. I had guests, suddenly they came, so I thought. I thought you had a call, so then I adjusted. But anyways, good. Yeah. Right. That's good. Sabadho vagbhiragryabhihi Sabadho vagbhiragryabhihi abhitushtava vaisurav abhitushtava vaisurav indramindranujan chaiva indramindranujan chaiva यथावन्मुनिपुत्रकः यथावन् मुनिपुत्रकः ततः प्रीतः सहस्राक्षः ततः प्रीतः सहस्राक्षः रहस्यस्तुतितोषितः रहस्यस्तुतितोषितः दीर्घमायुस्तदा प्रादात् एण्डिङ्ग् दीर्घमायुस्तदा प्रादात् शू स्टार्टिङ्ग् श शुनशेपाय वासवः शुनशेपाय वासवः स च राजानरश्रेष्ठ स च राजा नरश्रेष्ठ यज्ञस्य च समाप्तवान् यज्ञस्य च समाप्तवान् फलं बहुगुणं राम फलं बहुगुणौ राम सहस्राक्षप्रसादजम् सहस्राक्षप्रसादजम् विश्वामित्रोऽपि धर्मात्मा विश्वामित्रोऽपि धर्मात्मा भूयस्तेऽपे महातपाः भूयस्तेऽपि महातपाः पुष्करेषु नरश्रेष्ठ पुष्करेषु नरश्रेष्ठ दशवर्षशतानि च दशवर्षशतानि च ॐ तत्सत् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे इत्यार्षे श्रीमद् रामायणे वाल्मीकिहे आदिकाव्ये वाल्मीकिये बालकाण्डे आदिकाव्ये बालकाण्डे द्विषष्टितमः सर्गः हरि ओम् तत्सत् बालकाण्डे द्विषष्टितमः सर्गः हरि ओम् तत्सत् सबद्धो वाग्भिरग्रयाभिः अभितुष्टाववैसुरौ you say so वाग्भिरग्र्याभिः वाग्भिरग्र्या वाग्भिरग्रयाभिः ग्र्या सबद्धो वाग्भिरग्र्याभिः अभितुष्टाववैसुरौ इन्द्रमिन्द्रानुजं चैव यथा वन्मुनिपुत्रकः ततः प्रीतः सहस्राक्षः रहस्यस्तुतिस्तोषितः दीर्घमायुस्तदा प्रादात् शुनशेपाय वासवः शुनशेपाय वासवः स च राजा नरश्रेष्ठ यज्ञस्य च समाप्तवान् फलं बहुगुणौ राम सहस्राक्षप्रसादजम् विश्वामित्रोऽपि धर्मात्मा भूयस्तेऽपि महातपाः पुष्करेषु नरश्रेष्ठ दशवर्षशतानि च ॐ तत्सत्
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे द्विषष्टितमः सर्गः। हरि ओम् तत्सत्। Thank you, Nikhilji. While remaining bound, the young hermit boy, duly glorified, indeed the two divinities, Indra and his younger brother, Lord Vishnu, manifested as the divine dwarf by means of excellent hints. Propitiated through the mystic psalms and filled with delight, Indra, the thousand-eyed divinity, thereupon granted the boon of long life to Shunashepa that very moment. Nay, the said King Ambarisha, there is asterisk, according to Govindaraja, an esteemed commentator of the Ramayana, Ambarisha is no other than King Harishchandra, of whom a similar story is told in the Bhavarcha Brahmana. The said King Ambarisha too, O jewel among men, duly attained, O Rama, the manifold fruit of sacrifice yielded by the grace of Indra. The great ascetic Vishwamitra too, who is piety incarnate, began his austerities anew in the vicinity of the 3 lakes, going by the name of Pushkara for another 1,000 years, O jewel among the men. Thus ends the canto 62 in Balakanda of the glorious Ramayana of Valmiki, the work of a Rishi and the oldest of it. सबद्धो वाग्भिरग्र्याभिः अभितुष्टाव वै सुरौ इन्द्रमिन्द्रानुजं चैव यथावन्मुनिपुत्रकः ततः प्रीतः सहस्राक्षः रहस्यस्तुतितोषितः दीर्घमायुस्तदा प्रादात् शुनश्शेपाय वासवः स च राजा नरश्रेष्ठ यज्ञस्य च समाप्तवान् फलं बहुगुणं राम सहस्राक्षप्रसादजं विश्वामित्रोऽपि धर्मात्मा भूयस्तेऽपि महातपाः पुष्करेषु नरश्रेष्ठ 10 वर्षशतानि च ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 62तमः सर्गः। हरि ओम् तत्सत्। Shri Sita Ramachandrarpanamastu. With his kripa, we have somehow completed rushing through all the verses. But nevertheless, we need to keep the speed if we have aim of doing 24,000 verses. This is a little sacrifice, borrowing time from here and there, especially do with it, but can't help. We can't leave the chapter half. And eventually, if God wills, we might add more time or number of days in the week should be increased so that it's not like a lifetime, let it go on. You should also have in mind that this scripture also we should finish reading at least once. Right? So it's okay to borrow time and make other people wait. It hits somewhere inside, again and again we do, but we have no choice because our project is little bigger. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavasishyate. Om Shanti Shanti Shanti. Harihi Om. Shri Gurubhyo Namaha. Harihi Om. Shri Sita Ramachandrarpanamastu. Hari Om everyone. Thank you for joining. Next Sunday, we don't have a session because I'm traveling, and we'll meet a session after that. We have loads anyways done. So please revise some of the story. What was the Shapa? What was this? Something, go back and see again. Hari Om everyone. Hari Om. Hari Om Varshaji, thank you so much. Thank you. Hari Om. Hari Om. Thank you. Namaste ji. Namaste. Okay.